संवत्सरस्य शुक्लरायणे ग्रीष्मऋतौ उत्तमे मासे ज्येष्ठमासे शुक्लपक्षे अद्य दशम्युत्तर एकादश्यां शुभतिथौ वासरस्तु युक्तायां चित्तारक्षणयुक्तायां विजयलक्ष्मी समेत श्री महासुदर्शनस्य जन्मनक्षत्रयुक्तायां तिरुक्कच्चिनम्बि दिव्यसूरेः जन्मनक्षत्रयुक्तायां श्री शुभनक्षत्रविशिष्टायां शुभतिथौ श्री भगवदाज्ञा भगवत्कैङ्कर्यरूपा अस्य श्री देवदेवोत्तमस्य देवदासार्वभौमस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य श्री भूलिङ्गासमेतस्य श्री लक्ष्मीनारायण लक्ष्मी हयग्रीव लक्ष्मी वराह लक्ष्मी नृसिंहलक्ष्मी सुदर्शनादिस्वरूपस्य सीतालक्ष्मण हनुमत्समेत श्री रामचन्द्रस्वामिनः मुखोल्लासार्थं कैङ्कर्यरूपं सेवारूपम् आत्मनः शाण्डिल्यगोत्रोद्भवस्य नक्षत्रे श्रवणनक्षत्रे मकरराशौ जातस्य शर्मणः दिव्यांशजन्मणः आचार्यपीठे दामोदर अनंत श्री विभूषितस्य श्रीनिवास दामोदर श्रीनिवास रामानुजदासस्य मम सर्वेषां सकुटुम्बानां शिष्याणां प्रशिष्याणां च सर्वेषां क्षेमस्थैर्य विजयवीर्यारोग्यैश्वर्यादीनां उत्तरोत्तराभिवृद्ध्यर्थं यजमानानां च सर्वेषां क्षेमस्थैर्य विशेषतः मुख्य यजमानस्य पवनपञ्चम प्रेमपञ्चम नामधेयस्य च इत्येतेषां सर्वेषां नाम नक्षत्रनामराशौ जातानां च सर्वेषां सकुटुम्बानां ब्रह्मचारिणां च अध्येतॄणां च सर्वेषां ब्रह्मचारिणाम् आगतानां च सहितम् आगतानां च सर्वेषां धर्मधुरन्तराणां अनन्तश्रीविभूषितानां साधूनाम् आचार्याणां च सर्वेषां क्षेमस्थैर्य विजयवीर्यारोग्य